पूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ती। पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना। जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्चभावमुखनक्रगणैः समेता। दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जध्वजभक्तिमद्भ्यः। अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु माम् सदाजम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत्। देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली। समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः। निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः। विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः। सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन्। दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदकसञ्चयः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः। दुस्तापत्रयनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तं श्रये। यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये। यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम्। सर्वतन्त्रस्वतन्त्र।